ॐ श्रीगणेशाय नमः। अथ श्रीवामन स्तोत्र। अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिञ्जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः। सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये। यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं। यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जिताम्। यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां। यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदं यज्ञकर्मप्रबोधकाम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां। ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकाम्। हृत्पद्मनिलयोग्यानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां। यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत। मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः। देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः। त्वमेव जगतामीशो यन्नामास्ति परात्परः। त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः। उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण। अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर। तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि
यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभम् श्रीवामन देवार्पणमस्तु। आदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिञ्जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितां यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदं यज्ञकर्मप्रबोधकाम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकां हृत्पद्मनिलयोग्यानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव
पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभं श्रीवामन देवार्पणमस्तु। अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिञ्जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितां यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदं यज्ञकर्मप्रबोधकाम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः
न जानन्ति परं भावं तं वन्दे सर्वनायकं हृत्पद्मनिलयोग्यानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां यन्मुखात् ब्रह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभं श्रीवामन देवार्पणमस्तु। अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं
तं वन्दे पद्मजाधवां यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितां यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदं यज्ञकर्मप्रबोधकाम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकां हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभं श्रीवामन देवार्पणमस्तु। आदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिञ्जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे
नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितां यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदं यज्ञकर्मप्रबोधकाम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकां हृत्पद्मनिलयोग्यानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां यन्मुखाद् ब्रह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु
पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभं श्रीवामन देवार्पणमस्तु। अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिञ्जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितां यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदं यज्ञकर्मप्रबोधकाम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकां हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां यन्मुखाद् ब्रह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री
देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभं श्रीवामन देवार्पणमस्तु। आदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिञ्जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितां यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदं यज्ञकर्मप्रबोधकाम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकां हृत्पद्मनिलयोग्यानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां यन्मुखाद् ब्रह्मणो जातो
बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभं श्रीवामन देवार्पणमस्तु। आदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिञ्जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितां यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः
अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां यज्ञेश्वरं यज्ञभुजां यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदां यज्ञकर्मप्रबोधकाम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकाम् हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभं श्रीवामन देवार्पणमस्तु। अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिञ्जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य
शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितां यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदं यज्ञकर्मप्रबोधकाम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकां हृत्पद्मनिलयोग्यानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां यन्मुखाद् ब्रह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी
त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभम्। श्रीवामन देवार्पणमस्तु। अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितां यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदं यज्ञकर्मप्रबोधकाम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकां हृत्पद्मनिलयोग्यानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप
सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभं श्रीवामन देवार्पणमस्तु। अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिञ्जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जायन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितां यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितां यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितां नमामि यज्ञफलदं यज्ञकर्मप्रबोधकाम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणां ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकां हृत्पद्मनिलयोग्यानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणां यन्मुखाद् ब्रह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव ऊरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्
त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्रह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन्न न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभं श्रीवामन देवार्पणमस्तु।